अथ श्रीपाद श्रीपादश्रीवल्लभद्रमुं सदैव श्रीदतास्मान् पाहि देवादिदेव भावग्राहि यज्ञक्लेशहारिन् सुकीर्ते पुरात् कष्टात् उद्धरास्मान्नमस्ते त्वन्नो माता त्वम् पिताप्तोऽधिपस्त्वम् त्रातायोगक्षेमपि सद्गुरुस्त्वम् त्वम् सर्वस्वम्ना विश्वमूर्ते होरात् कष्टात् उद्धरास्मान्नमस्ते पापमम् तापमम् व्याधिम् आधिम् च दैन्यमि भीतिम् क्लेशमम् त्वम् हराशुत्वदैन्यमिम् त्रातारमनो वीक्ष ईशास्तजूर्ते कष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वतो शरण्यूकहर्ता पूर्णराते पूरात् कष्टात् उद्धरास्मान्नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभतिम् सत्सङ्गप्राप्तिम् देहि भुक्तिम् च मुक्तिम् भावासकर्चाखिरानन्दमूर्ते होरात् कष्टात् उद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवधरम् प्रपठेन् नियतो भक्त्या स श्रीदत्त भवेत् श्रीपादश्रीवल्लभदत्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राहि यज्ञक्लेशहारिन् सुफीर्ते कष्टात् उद्धरास्मान् नमस्ते नो माता त्वम् पिताप्तोऽधिपस्त्वमम् त्राता योगक्षेमसद्गुरुस्त्वमम् त्वम् सर्वस्वम् न प्रभो विश्वमूर्ते भोरात् कष्टात् उद्धरास्मान्नमस्ते पापमम् तापमम् व्याधिम् आधिं च क्लेशं त्वं क्लेशम् त्वम् त्रातारं त्रातारमनो वीक्ष ईशास्तधूर्ते भूरात् कष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वतो देवत्वम् शरण्यूकहर्ता पूर्वात्रेयानुग्रहम् पूर्णराते भूरात् कष्टात् उद्धरास्मान्नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभक्तिम् सतसङ्गप्राप्तिम् देहि भुक्तिम् च मुक्तिम् भावासतगुर्चाखिरानन्दमूर्ते होरात् कष्टात् उद्धरास्मान्नमस्ते श्लोकपञ्चकमेतदो लोकमङ्गलप्रवधनम् प्रपठेन्यतो नियतो भक्त्या स भवे। श्रीदत्त भवेत् श्रीपाद सदैव ीतदतास्मान् पाहि देवादिदेव भावग्राहि यज्ञक्लेशहारिन् सुकीर्ते भोरात् कष्टात् नमस्ते वन्मनो माता त्वं पिताप्तोधिपस्त्वम् योगक्षेमसद्गुरुस्त्वमम् त्वम् सर्वस्वमम् न प्रभो विश्वमूर्ते घोरात् कष्टात् उद्धरास्मान्नमस्ते पापमम् तापमम् व्याधिम् आधिम् च दयन्यम् त्वं क्लेशम् त्वम् त्रातारं त्रातारमनु वीक्ष ईशास्तधूर्ते भूरात् कष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता दाता न भर्ता त्वतो देवत्वं शरण्यूकहर्ता पूर्वात्रेयानुग्रहम् पूर्णराते भोरात् कष्टात् उद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभवतिम् सतसङ्गप्राप्तिं देहि भुक्तिं च मुक्तिम् भावा सकतिर्चाखिरानन्दमूर्ते घोरात्तष्टात् उद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवधनम् प्रपठे नियतो भवत्या स श्रीदत्त भवेत् श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्ततास्मान् पाहि देवादिदेव भावग्राहि सुकीर्ते घोरात् कष्टात् नमस्ते त्वन्नो माता त्राता योगक्षेमपि सद्गुरुस्त्वम् त्वम् नाप्रभो विश्वमूर्ते भोरात् कष्टात् उद्धरास्मान्नमस्ते पापमम् तापमम् व्याधिम् आधिं च दैन्यमिम् भीतिम् क्लेशम् त्वम् हराशुत्वदैन्यमम् नो वीक्ष जूर्ते घोरात् कष्टात् उद्धरास्मान्नमस्ते नान्यस्त्रातानापि दाता न भर्ता देवत्वं शरण्यो कहर्ता कुर्वात्रेयानुग्रहम् पूर्णराते भोरात् कष्टात् उद्धरास्मान्नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभक्तिम् सत्सङ्गप्राप्तिम् देहि भुक्तिम् च मुक्तिम् भावासकगर्चाखिरानन्दमूर्ते घोरात् कष्टात् उद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्त भवे भवेत् श्रीपादश्रीवल्लभद त्वं सदैव श्रीदत्ततास्मान् पाहि देवादिदेव भावग्राहि यक्लेशहारिन् सुकीर्ते ष्टात् उद्धरास्मान्नमस्ते त्वन्नो माता त्वं त्वमपिताप्तोऽधिपस्त्वमम् त्राता त्वम् सर्वस्वम् न नाप्रभो विश्वमूर्ते पुरात् कष्टात् उद्धरास्मान् नमस्ते पापमम् तापमम् व्याधिम् आधिम् च दयन्यमि भीतिम् क्लेशमम् त्वम् हराशुत्वदयन्यमम् त्रातारम नो वीक्ष ईशास्तधूर्ते पुरात् कष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो शरण्यूकहर्ता पूर्णराते पुरात् उद्धरास्मान नमस्ते धर्मे प्रीतिम् सन्मतिम् देवभक्तिम् सतसङ्गप्राप्तिम् देहि भुक्तिम् च मुक्तिम् भावा पुरात् दष्टात् उद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवधनम् प्रपठेन् नियतो भक्त्या स श्रीदत्त भवेत् श्रीवासुदेवानन्दसरस्वतीस्वामी विरचितम् घोरकष्टोद्धरणस्तोत्रम् सम्पूर्णम्